चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरभिः प्रभिन्नाभिशम्भोः नवभिरभिः मूलप्रकृतिभिः चतुष्षट्वांरिंशत् वशुतलकलाशरग्रीवलयः त्रिरेकाभिः सार्धं धवचरणकोना परिणतः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमभिविरञ्चे प्रहृदयः यदा लोकौसुख्यात् अमरललनायान्ति मनसा तदोभिर्दुष्प्रपामभि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुतावन्ति शदशः कलात्मेनिबन्धा कुशकलशविस्रस्तशिशया हठात्त्रुट्यत्काञ्च्यो विहलितदुकूल युवतया श्रीदौ षट्पञ्चाशत् द्विसहस्रमधिकपञ्चाशदुदके श्रुतासेत्वा षष्टिः चतुरधिकपञ्चाशदनिले दिविद्विषत्रिंशन् मनसि च सदुषष्टिः रीतिये मयूखास्तेषाम् आप्युपरि तव पादाम्बुजयूहम् शरज्योत्स्नाशुद्धा शशियुधजडाजूडमकुटां वरत्राशत्रान् स्फटिककटिका पुस्तककरां शकृन्नत्वा नत्वा कथमिव सदां सन्निततते मधुक्षीरद्राक्षा मधुरिमधुरिणः पनितय कवीन्द्राणां चेतः कमलवनबाला तपरुचिं भजन्ते ये शन्तः कदिचितरुणामेव भवति विरञ्चि प्रेयस्यास् करुणतरशृङ्गारलहरी कबीराग्भिर्वाग्भिर्विदधि सदा रञ्जनममी सवित्रीभिर्वासां शशिमणिशिला पङ्गरुचिभिः वशिन्यात्याभिस्त्वां सकजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गरुचिभिः वचोभिर्वाग्देवी वदनकमला मोद मधुरै तनुच्छायाभिस्ते तरणतरुणी श्रीशरणिभिः दिवं शर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्य स्त्रश्यत् वनहरिणशालीननयनः सहुर्वर्ष्या वर्ष्या गदिगदिन गीर्वाण कनिका मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तततो हरार्थं ध्यायेत्यो हरमहिषिते मन्मदकलां स सत्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमभ्याशु प्रमयति रवीन्दुस्तनयुगाम् किरन्ति मङ्गेभ्यः किरणनिकुरुम्बाम् अमृतरसं हृदि त्वामादत्ते हिमकिरकिलमूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तादिव इव ज्वरोप्लुष्टान् दृष्ट्या शुकयति सुधातारशिरयः।